सिद्धान्तबिन्दुः दशश्लोकी प्रकरणस्य आदिमं श्लोकं पठामः। न भूमिर्न तोयन्न तेजो न वायुः न खन्नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्। इदानीम् अस्माभिः कश्चन पूर्वपक्षो द्रष्टव्यो वर्तते। ननु अनुमानादिभिः आवरणं निवर्तते न वा? एतस्मादारब्धव्यं खलु। आवरणं नाम अज्ञानं प्रमाणजन्येन ज्ञानेन निवर्तते। नाम यथार्थज्ञानेन प्रमया अज्ञानं निवर्तते इति एतद् वेदान्ते प्रसिद्धम्। अत्र पूर्वपक्षी पृच्छति, प्रमाणजन्यं ज्ञानं यथार्थज्ञानं भवति। यथार्थज्ञानम् एव शास्त्रेषु प्रमा इत्युच्यते। प्रमायां न केवलं प्रत्यक्षम् अन्तर्भूतम् अपि तु अनुमित्यादिरपि। प्रत्यक्षम्, अनुमितिः, उपमितिः, अर्थापत्तिः, अनुपलब्धिः, एतत् सर्वं प्रमायामेव अंतर्भूतं वर्तते। एवं चेत् अनुमानादिभिः, अत्र एवं श्रद्धेयम्, अनुमानम् इति प्रमाणम् उच्यते, अनुमितिः इति ज्ञानम्। अनुमान प्रमाणेन यत् ज्ञानं जायते तज्ज्ञानम् अनुमितिः इत्युच्यते। प्रायः शास्त्रव्यवहारे एवं रूढिर्वर्तते। यद्यपि क्वचित् अनुमितिः अपि अनुमानम् इति वक्तुं शक्यते, तत्र दोषः नास्ति। तथापि शास्त्रे एवं रूढिर्वर्तते। अनुमानम् इति प्रमाणस्य नाम, अनुमितिः इति तज्जन्या प्रमा। तस्मात् अत्र ननु अनुमानादिभिः इत्यत्र अनुमानम् इति शब्दः प्रमाणार्थकः नास्ति। अत्र अनुमानम् इति शब्देन अनुमितिः अवगन्तव्या भवति। अनुमितिः इति प्रमा, ज्ञानं। कुतः इति चेत् आवरणस्य नाशः प्रमाणेन न भवति, किन्तु प्रमाणजन्येन ज्ञानेन भवति। तस्मात् अत्र
पूर्वपक्षी पृच्छति अनुमित्यादिभिः अपि नाम अनुमानादि प्रमाणजन्यैः अपि ज्ञानैः आवरणं नश्यति वा न वा इति। आवरणं निवर्तते वा न वा इति पूर्वपक्षी पृच्छति। तत्र उभयोरपि पक्षयोः पूर्वपक्षी दोषं प्रदर्शयति। यदि अनुमानादिभिः आवरणं निवर्तते तदापि दोषः अस्ति सिद्धान्तिनः मते। यदि न निवर्तते तथापि सिद्धान्तिनः मते दोषः अस्ति इत्येतत् पूर्वपक्षी प्रदर्शयति। कथम्? आद्ये साक्षात्कारिभ्रमस्यापि शङ्खपीतत्वादेः दिङ्मोहादेश्च श्वेतत्वादि अनुमानादिना निवृत्तिप्रसङ्गः। आद्ये पक्षे पूर्वपक्षिणा यः विकल्पः प्रदर्शितः निवर्तते वा न वा इति, तत्र आद्यः पक्षः निवर्तते इति पक्षः। यदि निवर्तते तर्हि कः दोषः? यदि अनुमानादिना आवरणं निवर्तते नाम अनुमित्यादिना आवरणं निवर्तते तर्हि कः दोषः? अत्र इदम् अवगन्तव्यम्। अनुमित्यादीनि ज्ञानानि परोक्षज्ञानानि भवन्ति। अनुमितिः कञ्चित् विषयं परोक्षतया एव बोधयति, न तु अपरोक्षतया। यथा पर्वते धूमं दृष्ट्वा वयं वह्नेः अनुमानं कुर्मः। धूमात् वह्नेः अनुमितिर्जायते। अस्मिन् ज्ञाने वह्निरस्ति, पर्वते वह्निरस्ति इत्यस्याम् अनुमितौ वह्नेः यज्ञानं वर्तते तत् परोक्षं भवति। तत्र वह्निः परोक्षतया एव भासते, न तु अपरोक्षतया। तस्मात् अनुमित्यादीनि ज्ञानानि परोक्षज्ञानानि, न तु अपरोक्षाणि। तस्मादत्र पूर्वपक्षिणः यच्चोद्यं वर्तते तस्य अभिप्रायः किं परोक्षप्रमया अनुमित्यादि परोक्षप्रमया आवरणं निवर्तते वा इति पूर्वपक्षिणः आशयः। यदि परोक्षप्रमया आवरणं निवर्तते तर्हि तत्र को दोषः? आद्ये पक्षे नाम निवर्तते इति पक्षे कः दोषः इति चेत् साक्षात्कारिभ्रमस्यापि शङ्खपीतत्वादेः दिङ्मोहादेश्च। भ्रमः वर्तते। भ्रमः इत्युक्ते भ्रमः अपि द्विविधो भवति। एकः परोक्षभ्रमः, अपरः अपरोक्षभ्रमः। परोक्षभ्रमः इत्युक्ते किम्? कश्चन चिन्तयति
कस्मिंश्चित् देशे विदेशे सुखं वर्तते तत्र वर्तमानाः सर्वे सुखिनः सन्ति इति कस्यचित् भ्रमो वर्तते। अमेरिका देशे वर्तमानाः सर्वेपि सुखिनः इति कस्यचित् भ्रमो वर्तते। इह उपविशन् सः तथा चिन्तयति। अयं भ्रमः परोक्षभ्रमः इत्युच्यते। किन्तु प्रायः बहवो भ्रमाः अपरोक्षाः भवन्ति। यथा कस्यचित् पित्तदोषो वर्तते, पित्तदोषवशात् श्वेतः शङ्खः पीतः दृश्यते। अयं भ्रमः अपरोक्षभ्रमः इत्युच्यते। नाम साक्षादेव सः शङ्खं पीतत्वेन पश्यति, पीतं शङ्खं पश्यति। अयं भ्रमः अपरोक्षभ्रमः। अपरोक्षभ्रमः एव साक्षात्कारिभ्रमः इत्यपि उच्यते। साक्षात्कारिभ्रमः इत्युक्ते अपरोक्षभ्रमः। रज्जौ सर्पभ्रमः अपि अपरोक्षभ्रमः एव। रज्जौ सर्पभ्रमः, आकाशे नैल्यभ्रमः, शङ्खे पीतत्वभ्रमः, दिङ्मोहः। दिङ्मोहः इत्युक्ते पूर्वादिक् वर्तते। कश्चन चिन्तयति इयं दिक् उदीची इति, उत्तरा इति। अयं दिग्भ्रमः। अयमपि अपरोक्षभ्रमः इत्येव स्वीकृतो वर्तते। पीतत्वादेः दिग्मोहादेश्च पीतत्वं शङ्खपीतत्वं दिग्मोहः इति अपरोक्षभ्रमस्य द्वौ दृष्टान्तौ। यदि परोक्षज्ञानेन अनुमित्यादिना परोक्षज्ञानेन यदि आवरणं निवर्तते तर्हि अनयोः दृष्टान्तयोरपि अनुमानादिना भ्रमस्य निवृत्तिः स्यात्। यथा दृष्टान्तः उच्यते श्वेतत्वादि अनुमानादिना कश्चन शङ्खं पीतत्वेन अनुभवति। यद्यपि सः शङ्खं पीतत्वेन अनुभवति तथापि तस्य ज्ञानं वर्तते शङ्खः पीतः नास्ति इति। सः अनुमानं करोति। कथम् अनुमानं करोति? अयं शङ्खः श्वेतः शङ्खत्वात् पूर्वदृष्टशङ्खवत् इत्यनुमानं करोति। तस्मात् तस्य अनुमितिर्जायते अयमपि शङ्खः श्वेतः इति। तस्मात् अस्य शङ्खस्य श्वेतत्वस्य परोक्षज्ञानं तस्य वर्तते, किन्तु प्रत्यक्षतः शङ्खस्य श्वेतत्वं तेन न अनुभूतम्। यदि परोक्षज्ञानम् अपि भ्रमं निवारयति तर्हि अयं शङ्खः श्वेतः इति यत् परोक्षज्ञानं वर्तते तेनापि तस्य भ्रमस्य निवृत्तिर्भवेत्।
शङ्खपीतत्वस्य निवृत्तिर्भवेत्, किन्तु तथा न भवति। अनुमितेः पश्चादपि सः शङ्खं पीतत्वेन एव अनुभवति इत्येतदस्माकम् अनुभवः सर्वैः ज्ञायते। तस्मात् अनुमानादिना निवृत्तिप्रसङ्गः, किन्तु तथा न भवति इत्येतद् दृष्टम्। तस्मादाद्ये अयं दोषः। दृष्टविपरीतं परोक्षज्ञानेन अपि अपरोक्षभ्रमस्य निवृत्तिः अंगीकार्या भवेत्, किन्तु तथा न भवति इति आद्ये दोषः। द्वितीये कः आद्ये यः दोषः उक्तः तत्र एष स्पष्टता अपेक्षिता भवति। अत्र पूर्वपक्षिणा किमुक्तं? परोक्षज्ञानेन आवरणस्य निवृत्तिर्भवति वा न वा इति पृष्टम्। तत्र आद्ये पूर्वपक्षिणा कः दोषः प्रदर्शितः? दोषप्रदर्शनावसरे पूर्वपक्षिणा किमुक्तम् इति चेत्, आद्ये पक्षे परोक्षज्ञानेन अपरोक्षभ्रमस्य निवृत्तिप्रसङ्गः इत्युक्तम्। अत्र अपरोक्षभ्रमनिवृत्तेः आवरणनिवृत्त्या सह कः सम्बन्धः इत्येतद् वक्तव्यं भवति। अवगम्यते खलु? पूर्वपक्षिणः चोद्यमासीत् आवरणं निवर्तते वा न वा इति, किन्तु दोषप्रदर्शनावसरे पूर्वपक्षिणा किमुक्तम्? आद्ये पक्षे भ्रमनिवृत्तिप्रसङ्गः इति। भ्रमनिवृत्तेः यदि भ्रमनिवृत्तिः दोषः अस्ति, तेन आवरणनिवृत्तौ कः दोषः अस्ति इत्येतद् अवगन्तव्यं खलु। तस्मात् सिद्धान्ती पूर्वपक्षी वदति, सिद्धान्ती न पूर्वपक्षी एव वदति, अधिष्ठानाज्ञानोपादानकत्वे भ्रमस्य तन्निवृत्तौ निवृत्तेः इति तस्य स्पष्टीकरणम्। अधिष्ठानाज्ञानोपादानकत्वे भ्रमस्य, भ्रमः अधिष्ठान अज्ञान उपादानकः। नाम भ्रमस्य उपादानं किम्? भ्रमस्य उपादानकारणं किम्? अधिष्ठान अज्ञानम्। रज्जु अज्ञानम्, रज्जौ अध्यस्यमानस्य सर्पस्य उपादानं भवति, नाम उपादानकारणं भवति इत्येतत् सिद्धान्तिनः मतम्। तस्मादेव उच्यते अधिष्ठानाज्ञानोपादानकत्वे भ्रमस्य। भ्रमः अधिष्ठानाज्ञानोपादानकः। अत्र अधिष्ठानाज्ञानोपादानकः इत्यत्र बहुव्रीहि समासः। अधिष्ठानाज्ञानम् उपादानं यस्य सः अधिष्ठानाज्ञानोपादानकः इति बहुव्रीहि समासः। भ्रमः अधिष्ठानाज्ञानोपादानकः। तस्मात् अधिष्ठाने निवृत्ते भ्रमस्यापि निवृत्तिः भवितव्या। तन्निवृत्तौ नाम अधिष्ठानाज्ञान निवृत्तौ।
यदा अधिष्ठानगतम् अज्ञानं निवर्तते तदा भ्रमस्यापि निवृत्तिः भवितव्या भवेदेव। तन्निवृत्तौ निवृत्तेः, तद्निवृत्तौ नाम अधिष्ठान अज्ञान निवृत्तौ आवरण निवृत्तौ भ्रमस्यापि निवृत्तेः। भ्रमस्यापि निवृत्तिः स्यात्। तस्मात् पूर्वत्र अस्य अन्वयः करणीयः। तस्मात् यदि परोक्षज्ञानेन यदि परोक्षज्ञानेन आवरणं निवर्तते तर्हि परोक्षज्ञानेन अपरोक्षभ्रमः अपि निवर्तते इति अंगीकार्यं भवेत्। कुतः? परोक्षज्ञानेन अपरोक्षभ्रमस्य उपादानभूतं यत् अधिष्ठानगतम् अज्ञानं वर्तते तस्य निवृत्तिर्भवेत्। यदि तस्य निवृत्तिः भवति तर्हि तस्य कार्यभूतः अपरोक्षभ्रमः अपि निवर्तेत। किन्तु तथा अस्माकम् अनुभवः नास्ति इति दोषः आद्ये पक्षे। नाम यदि अपरोक्षज्ञानेन यदि परोक्षज्ञानेन आवरणं निवर्तते तर्हि तेनैव परोक्षज्ञानेन आवरणस्य कार्यभूतः अपरोक्षभ्रमः अपि निवृत्तः स्यात्। किन्तु तथा न भवति इति आद्ये पक्षे दोषः अवगम्यते खलु। अपि च आद्ये पक्षे अन्योपि दोषः वर्तते। यौक्तिकज्ञानेन च ब्रह्मणः अविद्यानिवृत्तेः साक्षात्कारार्थं श्रवणमननापेक्षा न स्यात्। यौक्तिकज्ञानेन एव युक्तिजन्येन ज्ञानेन ब्रह्म अस्ति इति यौक्तिकं ज्ञानं कस्यचित् जायते। कयाचित् युक्त्या कश्चन अनुमिनोति ब्रह्म अस्ति इति। तेनैव ज्ञानेन ब्रह्मणः अविद्यानिवृत्तिः स्यात्। कुतः? इदं युक्तिजन्यं ज्ञानं परोक्षज्ञानं। यदि परोक्षज्ञानेन अपि आवरणं निवर्तते तर्हि अनेन यौक्तिकज्ञानेन एव ब्रह्मणः अज्ञानम् अपि निवर्तेत। यदि ब्रह्मणः अज्ञानं निवृत्तं तर्हि किं स्यात्? संसारोऽपि निवर्तेत। तदा यौक्तिकज्ञानेन एव मोक्षप्रसङ्गः स्यात्। यदि यौक्तिकज्ञानेन एव मोक्षप्रसङ्गः तर्हि साक्षात्कारार्थं श्रवणमननापेक्षा न स्यात्। ब्रह्म साक्षात्कारार्थं ब्रह्मणः सम्यग्ज्ञानार्थं साधनापेक्षा एव न स्यात्। कश्चित् शृणोति ब्रह्म अस्ति इति, तदा परोक्षज्ञानं जातं ब्रह्म अस्ति, तेनैव ब्रह्मणः अज्ञानं निवृत्तं, तदैव सः मुक्तो भवेत्। किन्तु तथा न भवति। यद्यपि कश्चन ब्रह्म अस्ति इति परोक्षतया अवगच्छति, ततः परं साक्षात्कारावाप्त्यर्थम् अपरोक्षज्ञानावाप्त्यर्थं तेन श्रवणादीनाम् अनुष्ठानं कार्यं भवति। तस्मात् परोक्षज्ञानेन अज्ञानं निवर्तते इत्यभ्युपगमे अयमपि दोषः अस्ति।
इति आद्ये पक्षे दोषः अभिहितः। इदानीं द्वितीये पक्षे कः दोषः इत्युच्यते। द्वितीये च वह्न्यादि व्यवहारो न स्यात् प्रतिबन्धकस्य विद्यमानत्वात्। द्वितीयः पक्षः कः इति चेत् परोक्षज्ञानेन आवरणं न निवर्तते इति पक्षः। परोक्षज्ञानेन आवरणं न निवर्तते इति पक्षः। प्रथमे पक्षे दोषः अस्ति। परोक्षज्ञानेन आवरणं निवर्तते इति पक्षे दोषः अस्ति इत्यतः कश्चन द्वितीयं पक्षम् अङ्गीकर्तुं प्रयतेत। तदा पूर्वपक्षी वदति अस्मिन्नपि पक्षे दोषः अस्ति इति उभयतः पाशा रज्जुः। पूर्वपक्षिणः विकल्पः उभयतः पाशा रज्जुरिव। यदि परोक्षज्ञानेन आवरणं न निवर्तते इत्यभ्युपगम्यते तदा को दोषः? द्वितीये च वह्न्यादिव्यवहारो न स्यात्। वह्न्यादिव्यवहारः एव न स्यात्। नाम कश्चन वह्निरस्ति इति अनुमानं करोति, अनुमानेन वह्निरस्ति इति जानाति। यदि पर्वते वह्न्यनुमानेन अज्ञानं न निवर्तते तर्हि वह्नेः अज्ञानं न निवृत्तम्। एवम् अङ्गीक्रियते चेत् वह्निविषयकः व्यवहारः न स्यात्। यद्विषये आवरणं वर्तते तस्य व्यवहारः एव न भवति। द्वितीये च वह्न्यादिव्यवहारो न स्यात्। यदि परोक्षज्ञानेन आवरणं न निवर्तते एव तर्हि परोक्षज्ञानविषयकः व्यवहारः एव न स्यात्। परोक्षज्ञानविषये परोक्षज्ञानस्य यः विषयः तदधिकृत्य यः व्यवहारो भवति सः व्यवहारः न स्यात्। किन्तु व्यवहारः भवति। व्यवहारः भवति इत्येतदस्माकं प्रसिद्धम्। यद्यपि अस्माभिः कश्चन देशो न दृष्टः तथापि तद्विषये व्यवहारः क्रियते। मया तत्र गन्तव्यम् इत्यादिकम् अस्माभिरुच्यते। कुतः? अस्माकं परोक्षज्ञानं वर्तते। तस्मात् परोक्षज्ञानादपि व्यवहारसिद्धिः भवत्येव। अनुमानेन अपि यदि वह्निर्ज्ञातः तदापि वयं वदामः पर्वते वह्निरस्ति इति। तादृशः व्यवहारः भवति। यदि आवरणं न निवर्तते इत्यभ्युपगम्यते तर्हि अयं व्यवहारः एव न स्यात् इति दोषः। कुतो व्यवहारः न स्यात्? प्रतिबन्धकस्य विद्यमानत्वात्। अज्ञानरूपस्य व्यवहारप्रतिबन्धकस्य आवरणं व्यवहारं प्रतिबध्नाति। तस्मात् आवरणं व्यवहारप्रतिबन्धकः प्रतिबन्धकम् इत्युच्यते। प्रतिबन्धकस्य विद्यमानत्वात् व्यवहारः न स्यात् इति द्वितीये पक्षे दोषः। तस्मात् सिद्धान्तिना परोक्षज्ञानेन आवरणं निवर्तते इत्यपि वक्तुं न शक्यते, आवरणं न निवर्तते इत्यपि वक्तुं न शक्यते।
आवरणं निवर्तते इत्युक्ते सति परोक्षज्ञानेन अपरोक्षभ्रमस्यापि निवृत्तिः स्यात्, किन्तु परोक्षज्ञानेन अपरोक्षभ्रमो न निवर्तते इत्येतत् प्रसिद्धम्। यदि न निवर्तते इत्युच्यते तर्हि व्यवहारः न स्यात्। परोक्षज्ञानेन व्यवहारस्य सिद्धिर्न स्यात् इति दोषः। अस्य समाधानम् अग्रे उच्यते द्विविधम् आवरणम्। एकम् असत्त्वापादकम् अन्तःकरणावच्छिन्न साक्षिनिष्ठम्, अन्यत् अभानापादकम् विषयावच्छिन्न ब्रह्मचैतन्यनिष्ठम्। अस्य समाधानत्वेन उच्यते द्विविधम् आवरणम् इति। आवरणं द्विविधम्। किं तद्विविधम् आवरणम्? एकम् असत्त्वापादकम्, एकम् आवरणम्, असत्त्वापादकम् आवरणम्। इदमेव पञ्चदश्याः सप्तमे प्रकरणे असत्त्वावरणम् इत्युक्तं वर्तते। आवरणं द्विविधमुक्तम्, असत्त्वावरणम् अभानावरणम् इति। असत्त्वापादकम् आवरणम् एकम् आवरणम्। असत्त्वापादकम् आवरणम् इत्युक्ते यत् आवरणं विद्यमानं वस्तु नास्ति इति प्रतीतिं जनयति। विद्यमाने वस्तुनि नास्ति इति प्रतीतिं जनयति। तादृशम् आवरणम् असत्त्वावरणम् इत्युच्यते। एकम् असत्त्वापादकम् आवरणम्। इदम् असत्त्वापादकम् आवरणम् कुत्र वर्तते, कुत्र तिष्ठति? असत्त्वापादकस्य आवरणस्य आश्रयः कः इत्येतदुच्यते अन्तःकरणावच्छिन्न साक्षिनिष्ठम्। असत्त्वापादकम् आवरणम् अन्तःकरणावच्छिन्ने साक्षिणि तिष्ठति। नाम अन्तःकरणावच्छिन्नः साक्षी अस्य आवरणस्य आश्रयः। नाम इदम् आवरणम् अन्तर्वर्तते। अस्माकम् अन्तःकरणे यः साक्षी वर्तते तस्मिन् इदम् आवरणं वर्तते। नाम इदम् अन्तः वर्तते, बहिः विषयदेशे नास्ति। असत्त्वापादकम् आवरणं बहिः विषयदेशे नास्ति, अन्तर्वर्तते। अन्यत् अभानापादकम् विषयावच्छिन्न ब्रह्मचैतन्यनिष्ठम्। अन्यत् आवरणम्, द्वितीयम् आवरणम् अभानापादकम् आवरणम्। इदमेव अभानावरणम् इत्युच्यते। अभानापादकम् आवरणम् इत्युक्ते न भाति इति व्यवहारजनकम् आवरणम्। यथा पञ्चदश्यां दशमदृष्टान्तः प्रदर्शितः। दशमः नास्ति इति काचन प्रतीतिः। तस्य हेतुः असत्त्वावरणम्।
दशमो न भाति, दशमः न दृश्यते इति अन्यः व्यवहारः। अस्य हेतुः अभानावरणम्। अभानावरणं कुत्र तिष्ठति इत्येतदप्युच्यते विषयावच्छिन्न ब्रह्मचैतन्यनिष्ठम्। अभानावरणं विषयावच्छिन्न ब्रह्मचैतन्ये तिष्ठति। नाम अस्य आवरणस्य आश्रयः विषयावच्छिन्नं ब्रह्मचैतन्यं भवति। नाम विषयदेशे इदम् आवरणं तिष्ठति। पूर्वम् आवरणम् अन्तःकरणदेशे तिष्ठति, इदम् आवरणं विषयदेशे तिष्ठति। यदि विषयः बहिर्वर्तते, बहिर्देशे वर्तते, तर्हि इदम् आवरणं बहिरेव तिष्ठति। यदि विषयः दूरे अस्ति, तर्हि इदम् आवरणम् अपि दूरे एव अस्ति। तस्मात् परोक्षज्ञानेन अभानावरणस्य निवृत्तिर्न भवति। कुतः इत्युक्ते परोक्षज्ञानं विषयदेशं प्रति न गच्छति। परोक्षज्ञानरूपा या अन्तःकरणवृत्तिर्वर्तते सा विषयं न व्याप्नोति। परोक्षज्ञानं तु अत्रैव वर्तते। यथा अमेरिकादेशे कश्चन अस्ति इति ज्ञानं वर्तते, किन्तु तद् ज्ञानम् अमेरिकादेशपर्यन्तं न गच्छति, अत्रैव तिष्ठति। तस्मात् परोक्षज्ञानेन अभानावरणस्य निवृत्तिर्न भवति, किन्तु असत्त्वावरणस्य निवृत्तिर्भवति इत्येतद् विवक्षितम्। अत्र आवरणद्वयस्य स्वीकारे आवरणद्वयं वर्तते। इमे आवरणे अनयोः आवरणयोः कश्चन अन्तर्वर्तते, कश्चन बहिर्वर्तते। किञ्चिदावरणम् अन्तर्वर्तते, किञ्चिदावरणं बहिर्वर्तते इत्यत्र किं प्रमाणम् इति चेत् ग्रन्थकृद् वदति अस्माकम् अज्ञानस्य अनुभवः कथं भवति, घटमहं न जानामि उभयावच्छेदेन अनुभवात्। यदा अस्माकम् अज्ञानस्य अनुभवो भवति तदा तत् अज्ञानं कुत्र अनुभूयते? अहं घटं न जानामि, घटम् अहं न जानामि इति अज्ञानम् अनुभूयते। इत्युक्ते तत्र अज्ञानस्य व्याप्तिः मयि अपि वर्तते, घटे अपि वर्तते। अज्ञानं मया सम्बद्धं, घटेन च सम्बद्धं भवति। इति उभयावच्छेदेन। उभयावच्छेदेन इत्युक्ते अहम् इति अहङ्कारेण, नाम अन्तःकरणेन च अज्ञानं सम्बद्धं वर्तते। इत्युक्ते अज्ञानम् अन्तःकरणदेशे अपि वर्तते। घटम् इति घटं न जानामि इति तत्र विषयः अपि वर्तते। इत्युक्ते विषयप्रदेशे अपि अज्ञानं वर्तते। नाम अन्तःकरणावच्छेदेन विषयावच्छेदेन च अज्ञानम् अनुभूयते, उभयावच्छेदेन अज्ञानम् अनुभूयते। तस्मात्
अस्माभिः एवम् अवगन्तुं शक्यते घटविषयकं यद् आवरणम् अस्ति तत् अन्तः अप्यस्ति बहिरप्यस्ति इति। अंतःकरणदेशे अपि एकम् आवरणं वर्तते, बहिः घटप्रदेशे अपि एकम् आवरणं वर्तते इति अस्माभिः अभ्युपगन्तुं शक्यते। तत्र आद्यं परोक्षापरोक्ष साधारण प्रमाण ज्ञान मात्रेण निवर्तते। तत्र नाम तयोः आवरणयोः असत्वापादक आवरणम् अभानापादकम् आवरणम् इति द्वयोः आवरणयोः मध्ये आद्यम् आवरणं नाम असत्वापादकम् आवरणम् परोक्षापरोक्ष साधारण प्रमाण ज्ञान मात्रेण निवर्तते। प्रमाण ज्ञान मात्रेण निवर्तते नाम प्रमाणजन्येन ज्ञानेन ज्ञान मात्रेण निवर्तते इत्युक्ते अस्य निवर्तने अपरोक्ष ज्ञानम् एव अपेक्षितम् इति नियमः नास्ति। परोक्ष ज्ञानेन अपि निवर्तते, अपरोक्ष ज्ञानेन अपि निवर्तते असत्वापादकम् आवरणम्। तस्मादेवोक्तं परोक्ष अपरोक्ष साधारण नाम परोक्षं वा अपरोक्षं वा प्रमाणज्ञानं प्रमाणजन्यं ज्ञानं तेन ज्ञानेन असत्वापादकम् आवरणं निवर्तते इत्युक्ते अस्य निवर्तने असत्वापादकम् अस्य निवर्तने अपरोक्षज्ञानम् एव भवेदिति नियमः नास्ति। परोक्षज्ञानेन अपि असत्वावरणं निवर्तते किन्तु अभानावरणं न निवर्तते। अनुमिते अपि वह्न्यादौ नास्तीति प्रतीत्यनुदयात्। अत्र दृष्टान्तः सिद्धान्तिना प्रदर्श्यते। अनुमिते अपि वह्न्यादौ यदा वह्नेः अनुमितिर्जायते तेनापि तयापि अनुमित्या अपि नास्तीति प्रतीत्यनुदयात्। वह्नि नास्ति इति प्रतीतिः न उदेति। नाम यदा पर्वते वह्निरस्ति इति पर्वतो वह्निमान् इति अनुमितिर्जाता, अनुमानात् पश्चात् वह्निः नास्ति इति प्रतीतिर्न जायते। वह्निः नास्ति इति प्रतीतिः न जायते इत्युक्ते तत्र असत्वापादकम् आवरणं निवृत्तम् इति अवगन्तव्यम्। यदा असत्वापादकम् आवरणं निवृत्तं तदा वह्निः नास्ति इति प्रतीतिर्न जायते। किन्तु तदापि नाम वह्न्यनुमितेः पश्चादपि वह्निर्न भाति इत्यनुभवः न निवर्तते। तत्तु अस्ति। वह्निः न भाति इति प्रतीतिर्भवति, इति व्यवहारः भवति। तस्मात् अनुमितेः अभानावरणं न निवर्तते इति सिद्धम्। द्वितीयं तु साक्षात्कारेण एव निवर्तते। द्वितीयम् इत्युक्ते अभानावरणम् अभानापादकम् आवरणम्। इदम् आवरणं साक्षात्कारेण एव, साक्षात्कारेण इत्युक्ते
अपरोक्षज्ञानेन एव प्रत्यक्षज्ञानेन एव निवर्तते। अभानावरणे एवं नियमः अस्ति। अभानावरणम् अपरोक्षज्ञानेन एव निवर्तते। कुतः इत्युक्ते अपरोक्षज्ञानम् एव विषयदेशं प्रति गत्वा विषयं व्याप्नोति, विषयव्यापकं भवति। किन्तु परोक्षज्ञानं विषयदेशं न गच्छति। अत्र हेतुः ग्रन्थकृता एव स्पष्टीक्रियते। यदाश्रयं यदाकारं ज्ञानं तदाश्रयं तदाकारम् अज्ञानं नाशयति इति नियमात्। अत्र कश्चन नियमः वर्तते। कीदृशं ज्ञानं कीदृशम् अज्ञानं नाशयति इति। यदाश्रयं यदाकारं ज्ञानं नाम कस्यचित् ज्ञानस्य यः आश्रयः यश्च तस्य आकारः तादृशं ज्ञानं तदाश्रयं तदाकारम् अज्ञानं नाशयति। तदाश्रयं तदाकारम् अज्ञानं तादृशं ज्ञानं नाशयति। इदं किञ्चित् स्पष्टतया अवगन्तव्यं। तत्र अज्ञानस्य नाशने यस्य अज्ञानं वर्तते नाम अज्ञानस्य यः आश्रयः सः एव आश्रयः ज्ञानस्यापि भवेत्। तदा एव तज्ज्ञानं तस्य अज्ञानस्य नाशने समर्थं भवति। इत्युक्ते मम अज्ञानं वर्तते। मम अज्ञानम् इत्युक्ते अहम् अज्ञानस्य आश्रयः। मम अज्ञानम् इत्युक्ते अहम् अज्ञानस्य आश्रयः। देवदत्तस्य ज्ञानेन मम अज्ञानं न निवर्तते। देवदत्तः कश्चन अन्यः इत्युक्ते ज्ञानस्य आश्रयः देवदत्तः। देवदत्ते ज्ञानं वर्तते चेत् मयि वर्तमानम् अज्ञानं न निवर्तते। तस्मात् एवं नियमः कर्तुं शक्यते। यदाश्रयम् अज्ञानं तत् यत् अज्ञानं यदाश्रयं तत् अज्ञानं तदाश्रयेण ज्ञानेन निवर्तते। यदाश्रयं यत् अज्ञानं यदाश्रयं तत् अज्ञानं तदाश्रयेण ज्ञानेन निवर्तते इति एकः नियमः। नाम आश्रययोः समानत्व नाम अज्ञानस्य ज्ञानस्य च आश्रयः समानः स्यात् तदेव तेन ज्ञानेन तत् अज्ञानं निवर्तयितुं शक्यते इति एकः नियमः। अपरः नियमः यदाकारं ज्ञानं तदाकारम् अज्ञानं नाशयति। नाम ज्ञानस्य अज्ञानस्य च आकारः समानः स्यात्। अत्र आकारः इत्युक्ते विषयः विवक्षितः। यदि घटस्य अज्ञानस्य विषयः घटः, घटविषयकम् अज्ञानं केन ज्ञानेन निवर्तते? घटविषयकेन एव अज्ञानेन निवर्तते। घटविषयकम् अज्ञानं पटविषयकेन ज्ञानेन निवर्तयितुं न शक्यते।
एवं नियमद्वयं वर्तते। तत् उभयम् अपि एकीकृत्य अत्र प्रदर्शितो वर्तते। यदाश्रयं यदाकारं ज्ञानम्। अत्र यत् इत्यत्र प्रथमः यत् शब्दः देवदत्तः इति स्वीकुर्मः। देवदत्ताश्रयं द्वितीयः यत् शब्दः घटः इति स्वीकुर्मः। देवदत्ताश्रयं घटाकारं ज्ञानम्। तदाश्रयं नाम भूयोपि देवदत्ताश्रयं। देवदत्ताश्रयं घटाकारम् अज्ञानं नाशयति इति नियमात्। इति नियमः वर्तते। अत्र सिद्धान्तिना पूर्वं किमुक्तम्? अज्ञानस्य आश्रयः उभयावच्छिन्नो वर्तते। यद्यपि अज्ञानस्य आश्रयः वस्तुगत्या देवदत्तः एव, किन्तु देवदत्तस्यापि तद् अज्ञानम् उभयावच्छिन्नं तिष्ठति। एकम् अन्तःकरणावच्छिन्नं वर्तते, नाम अज्ञानस्य एकः भागः यः यत् असत्त्वावरणम् इत्युच्यते तत् अन्तःकरणावच्छिन्नं तिष्ठति। अपि च अज्ञानस्य द्वितीयः भागः नाम अभानावरणं तत् विषयदेशावच्छिन्नं तिष्ठति। तत्र देशे भेदः वर्तते। वस्तुगत्या सः अपि तत्रापि तस्यापि अज्ञानस्य आश्रयः देवदत्तः एव, किन्तु तत् देवदत्तस्य अन्तःकरणे नास्ति, तत् बहिर्वर्तते। तस्मात् यदा ज्ञानम् अन्तःकरणे एव वर्तते, नाम परोक्षज्ञानं, परोक्षज्ञानस्य आश्रयः कः? अन्तःकरणम् एव। परोक्षज्ञानं विषयदेशं न गच्छति, तत्तु अन्तःकरणे एव तिष्ठति। तस्मात् परोक्षज्ञानम् अन्तःकरणाश्रितम् अज्ञानम् एव नाशयति, न तु विषयदेशे वर्तमानम् अज्ञानम्। तस्मात् परोक्षज्ञानम् असत्त्वावरणम् एव नाशयति इति स्पष्टम्। किन्तु अपरोक्षज्ञानम् अन्तःकरणे अपि वर्तते, विषयदेशम् अपि व्याप्नोति। इत्युक्ते तत् उभयगतम् अपि अज्ञानं नाशयति। उभयावच्छिन्नम् अपि अज्ञानं नाशयति। तस्मात् अपरोक्षज्ञानेन असत्त्वावरणस्य अभानावरणस्य च नाशो भवति इति सिद्धम्। परोक्षज्ञानस्य इन्द्रियविषयसन्निकर्षाभावेन ज्ञानस्य अन्तःकरणमात्राश्रयत्वात्। परोक्षज्ञानस्य इन्द्रियविषयसन्निकर्षः नास्ति। इत्युक्ते परोक्षज्ञानं विषयदेशं न गच्छति। कुतो न गच्छति इत्युक्ते परोक्षज्ञाने इन्द्रियविषयसन्निकर्षः नास्ति। यदा पर्वते वह्निरस्ति इति अनुमानं जायते, अनुमितिर्जायते, तदा वह्नि अस्माकं चक्षुरिन्द्रियस्य वह्निना सह सम्बन्धः नास्ति। चक्षुषः सम्बन्धः वह्निना सह नास्ति। इत्युक्ते इन्द्रियविषयसन्निकर्षः नास्ति। तस्मात् ज्ञानं विषयदेशे नास्ति। यस्मात् इन्द्रियविषयसन्निकर्षो न भवति, तस्मात्
परोक्षज्ञानम् इन्द्रियदेशं न गच्छति, परोक्षज्ञानं विषयदेशं न गच्छति, तत्तु अंतःकरणे एव वर्तते। अंतःकरणमात्राश्रयत्वात् परोक्षज्ञानम् अंतःकरणमात्रम् आश्रित्य तिष्ठति। तस्मात् परोक्षज्ञानेन अंतःकरणावच्छिन्नम् अज्ञानम् यत् असत्त्वावरणम् इत्युच्यते तन्मात्रं निवर्तते। किन्तु अपरोक्षज्ञानस्य एव विषयव्यापारजन्यत्वेन विषयांतःकरण उभयजन्यत्वेन तदुभयनिष्ठत्वात् अपरोक्षज्ञानस्य एवकारेण परोक्षज्ञानं निवारितम्। अपरोक्षज्ञानस्य एव विषयव्यापारजन्यत्वेन अपरोक्षज्ञानं विषयव्यापारजन्यम्। विषयव्यापारजन्यम् इत्युक्ते विषयेण सह इन्द्रियस्य यः सम्बन्धो वर्तते तेन अपरोक्षज्ञानस्य उत्पत्तिर्भवति। यथा चक्षुषा सह यदा विषयस्य सन्निकर्षो भवति, वह्न्यादेः विषयस्य सन्निकर्षो भवति, तदा तस्य विषयस्य अपरोक्षज्ञानं जायते। तस्मात् अपरोक्षज्ञानं विषयव्यापारजन्यम् इत्युच्यते। विषयव्यापारजन्यम् इत्युक्ते इन्द्रियविषयसन्निकर्षजन्यम् इत्यभिप्रायः। तस्मात् विषयांतःकरण उभयजन्यत्वेन अपरोक्षज्ञानं विषयदेशे अंतःकरणदेशे उभयत्रापि अपरोक्षज्ञानं जायते, नाम उभयं व्याप्य जायते। तस्मात् तदुभयनिष्ठत्वात् तस्माद् अपरोक्षज्ञानं अंतःकरणदेशे अपि वर्तते, विषयदेशे अपि वर्तते। तस्मात् अपरोक्षज्ञानेन उभयनिष्ठम् आवरणं नश्यति। तदुक्तम् एतदेव क्वचिदुक्तम्। परोक्षज्ञानतो नश्येत् असत्त्वावृत्तिहेतुता। परोक्षज्ञानतः नाम परोक्षज्ञानेन असत्त्वावृत्तिहेतुता नश्येत्, असत्त्वावरणं नश्यति इत्यभिप्रायः। अपरोक्षधिया नश्येत् अभानावृत्तिहेतुता। अपरोक्षज्ञानेन अभानावृत्तिहेतुता नाम अभानावरणं नाम अभान प्रयोजकम् अज्ञानम्, अभान प्रयोजकम् अज्ञानम् अपरोक्षधिया नश्यति, अपरोक्षज्ञानेन नश्यति। इति तेन अनुमानादौ असत्त्वावरणनाशात् तत्र तद्व्यवहारः। अनेन अस्माकं व्यवस्था सिद्ध्यति। कीदृशी व्यवस्था इत्युक्ते अनुमानादौ अनुमित्यादौ, अनुमानम् इत्युक्ते अनुमितिः, अनुमित्यादौ असत्त्वावरणनाशात् नाम अनुमित्यादिना परोक्षज्ञानेन अपि असत्त्वावरणस्य नाशः भवति। असत्त्वावरणनाशादेव तत्र तद्व्यवहारोऽपि भवति। व्यवहारार्थम् असत्त्वावरणस्य नाशः अपेक्षितः, तत्तु परोक्षज्ञानेन अपि भवति। अभानावरणनिवृत्त्या च सोपाधिक साक्षात्कार भ्रमनिवृत्तिरिति।
अभानावरणनिवृत्त्या किं भवति? सोपाधिकसाक्षात्कारभ्रमस्य निवृत्तिर्भवति। साक्षात्कारभ्रमस्य निवृत्तिः नाम अपरोक्षभ्रमस्य निवृत्तिः केन सिद्ध्यति इति चेत् अभानावरणनिवृत्त्या एव सिद्ध्यति। तत्तु असत्त्वावरणनिवृत्त्या न सिद्ध्यति इति व्यवस्था। द्विविधस्य आवरणस्य स्वीकारेण ईदृश्याः व्यवस्थायाः सिद्धिर्भवति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम।